ஸ்ரீமத் பாகவதம் மூன்றாவது ஸ்கந்தம் 31வது அத்தியாயம். அத ஏகத்ரிம்ஷோऽध्यायः. ஸ்ரீபகவானுவாச்ச கர்மணா दैव நேத்ரேன ஜந்துர்தேகோபபத்தயே ஸ்ரீயா பிரவிஷ்ட உதரம் பும்சோரேதகணாஸ்ரயः கலலம் த்வேகராத்ரேன பஞ்சராத்ரேன புத்புதம் தசாகேன து கர்கந்தோபேஷ்யண்டம் வா ததः பரம் மாசேன து சிரோத்வாभ्यां பாஹ்வங் க்ரியாத்யங்கவிக்ரகः न खलो मास्ति चर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः चतुर्भिर्धा तव सप्त पञ्चभिक्षुत्रुदुद्भवः षड्भिर्जरायुणा वीतः कुक्षो भ्राम्यति दक्षिणे मातुर्जग्धान्नपानाद्यैरे दधातुरसम्मते शेते विन्मूत्रयो गर्ते स जन्तुसम्भवे कृमिभिक्षत सर्वाङ्गसौकुमार्यात् प्रतिक्षणम् मूर्छामाप्नोत्युरुक्लेशस्तत्रत्येक्षुदितैर्मुहुः कतुतीक्ष्णोष्णलवणरुषाम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेतनः उल्बेन संवृतस्तस्मिन्नन्त्रैष बहिरावृतः आस्ते कृत्वा शिरकुक्षो बुग्नपृष्ठशिरोदरः अकल्पस्वाङ्गश्चेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिदैवात् कर्मजन्मशतोद्भवम् स्मरन् दीर्घमनुच्छ्वासं शर्म किं नाम विन्दते आरभ्य सप्तमान्मासात् लब्धबोधोऽपि वेपितः नैकत्रास्तेषूतिवातैर्विष्टा भूरिव सोदरः नातमान ऋषिर्भीतः सप्तभद्रीकृताञ्जलिः स्तुवीततं विक्लवया वाचा येनोद्धरेऽर्पितः जन्तुरुवाच तस्योपसन्नमवितुं जगदिच्छयात नानातनोर्भुवि चलचरणारविन्दम् सोऽहं व्रजामि शरणं ह्यकुतोऽभ्यं मे येनेदृशी गतिदर्शय सतोऽनुरूपा यस्त्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमघण्टबोध मातप्यमान हृदयेव सितं नमामि य पञ्चभूतरचिते रहितशरीरे छन्नो यतेन्द्रियगुणार्थचितात्मकोऽहम् तेनाविकुण्ठमहिमानं ऋषिं तमेनं वन्दे परं प्रकृतिपुरुषयोपुमांसम् यन्माययोरुगुणकर्मनिबन्धनेऽस्मिन् संसारिके पतिचरं स्ततभिश्रमेण नष्टस्मृतिपुनरयं प्रवृणीतलोकं युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदेतदददात् कथमः स देव श्रैकालिकं स्थिरचरेष्वनुवर्तितांशः तं जीवकर्मपदवीमनुवर्तमाना स्थापत्रयोपशमनाय वयं भजेम
देह्यन्यदेहविवरे जठराग्निनासृग् विन्मूत्रकुपपतितो वृषदप्तदेहे इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधिर्भगवन् गधानो येनेदृशीं गतिमसौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं दिशनयाननुसप्तवद्रिः शारीरखेदमशरीर्यपरस्वदेहे यसृष्टयासं तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भाननिर्जिगमिषे बहिरन्तकूपे यत्रोपयातमुपसर्पति देवमाया मिथ्यामतिर्यदनु संसृतिचक्रमेतत् तस्मादहं विगतविक्लवमुद्धरिष्य आत्मानमासु तमसः सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रं मामे भविष्यदुपसादित विष्णुपादः कपिल उवाच एवं कृतमतिर्गर्भे दशमास्यस्तु वन् ऋषिः सद्य क्षिपत्य वाचीनं प्रसूत्यैषूतिमारुतः तेनावसृष्ट सहसा कृत्वा वाक्शिर आतुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हतं स्मृतिः पतितो भुव्यशृङ्मूत्रे विष्ठा भूरिव चेष्टते रोरुयति गते ज्ञाने विपरीतां गतिं गतः परच्छन्दं न विदुषा पुष्यमाणो जनेन सह अनबिभ्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितोषुषिपर्यङ्के जन्तुस्वेदर्जदूषिते नेशकण्डूय नेङ्गाणामासनोत्थानचेष्टने तुदन्त्यामत्वचं दंशामशकामद्गुणादयः रुदन्तं विगतं ज्ञानं कृमय कृमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानादित्थमन्युषु चार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामेष्वन्ताय चात्मनः भूते पञ्चभिरारब्धे देहे देह्यबुधो सकृत् अहं ममेत्य सद्ग्राह करोति कुमतिर्मतिं तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिं यो नो याति ददक्लेशम् अविद्या कर्मबन्धनः यत्यसद्भिप्पति पुनः शिष्णोद्धरकृतोद्यमैः आश्रितो रमते जन्तुस्तमो विशति पूर्ववत् सत्यं शौचं दयां मौनं बुद्धिश्रीर्क्रीर्यशक्षमा शमोधमो भगवश्चेति यत्साङ्गात्यातिसंक्षयम् तेष्वाशान्तेषु मूढेषु कण्ठितात्मस्वसाधुषु
सङ्गं न कुर्याच्चोच्येषु योषित्किरीटामृगेषु च न तथास्य भवेन्मोहो बन्धशान्यप्रसङ्गतः योषित्सङ्घात्यथा पुंसो यथा तत्सङ्गिसङ्गतः प्रजापति स्वां दुहितरं दृष्ट्वा तत्रूपदर्शितः रोहिद्भूतां सोन्वधावतृक्षारुभिहतत्रपः तत्सृष्टसृष्टेषु कोन्वकण्ठिदधीं पुमान् ऋषिं नारायणं मृते योषिन्मय्येह बलं मे पश्य मायाया श्रीमय्या जयिनो दिशां या करोति पथाक्रान्तान् ब्रुविजृम्भेन केवलं सङ्गं न कुर्यात् प्रमदासु जातु योगस्य परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मा लाभो वदन्ति या निरयद्वारमस्य योपयाति शनैर्माया योषिद्धेव विनिर्मिता तामीक्षेतात्मनो मृत्युं तृणैकूपमिवावृतम् या मन्यते पतिं मोहान् मन्मायां वृषभायतीम् स्त्रीत्वं श्रीसङ्गतः प्राप्तो वित्ताप्त्यगृहप्रदम् तामात्मनो विजानीयात् पथ्यगृहात्मकम् दैवोपसादितं मृत्युं मृगयोर्गायनं यथा देहेन जीवभूतेन लोकाल्लोकमनुव्रजन् पुण्यान एव कर्माणि करोत्यविरतं पुमान् जीवो ह्यस्यानुगो देहो बुधेन्द्रियमनोमयः तन्निरदोऽस्य मरणमाविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येक्षा योग्यता यदा तत्पञ्चत्वमहं मानादुत्पत्तिद्रव्यदर्शनम् यथाक्ष्णो द्रव्यावयवदर्शना योग्यता यदा तदैव चक्षुषो द्रष्टृत्वा योग्यतानयोः तस्मान्न कार्यसन्त्रासो न कार्पण्यं न सम्भ्रमः भूत्वा जीवगतिं धीरो मुक्तसङ्गशरोधिः सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया मायाविरचिते लोके शरण्यस्य कलेवरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने जीवगतिर्नामैकत्रिंशोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।